सेफ डीडी न्यूज पर। कारणेन विना कार्यं न च नामोपपद्यते। कदा क इव खेकेन दृष्टो लब्धः स्फुटो द्रुमः। संस्कृतेः विविधगुणगरिमाणम् आसेवमानाः अयि वार्तावली समीक्षकाः संस्कृतरसमहिमानं पुनः पुनः प्रसारयितुं भवत्सम्मुखम् आगताः वयम्। अहमेष नारायणदत्तमिश्रः, अहं च गवीशद्विवेदी। नमस्कुर्वः संस्कृतप्रियान् प्रियदर्शकान्। अयि सुहृद्दर्शकाः, साभिवादनं सम्प्रति वार्तावली प्रस्तुतिक्रमं समारभामहे सुभाषितेन। आम्, गुणसम्पन्नतां श्लाघयितुं प्रस्तुमः एतत् क्रमिकम् अभिनवं सुभाषितम्। अब्रुवन् कस्यचिन्निन्दामात्मपूजामवर्णयन् विपश्चित् गुणसम्पन्नः प्राप्नोत्येव महद्यशः। जो किसी की निंदा नहीं करता और अपनी श्रेष्ठता सिद्ध करने के लिए बढ़ा चढ़ाकर स्वयं की प्रशंसा नहीं करता, वैसा उत्तम गुण संपन्न विद्वान ही महान यश को प्राप्त करता है। Only a learned person who neither criticizes anyone nor exaggerates their self-praise to prove their superiority attains great fame. नूनं श्रेष्ठता प्रतिपादनाय न वचसा प्रत्युत कर्मणा एव व्यवहरणीयं सर्वैः। वचसा कर्मणां ससंग्रहं समुपस्थापनमपि अस्माभिः कर्तव्यम्। सत्यम्। अतएव वयं प्रस्तुमः सम्प्रति साप्ताहिकीः संक्षिप्तीकृताः प्रवाहिवार्ताः एताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः नवदिल्ल्यां पर्यावरणविषये ऐषमः राष्ट्रियसम्मेलनम् उद्घाटितवती। एनजीटीटी राष्ट्रिय हरिताधिकरणद्वारा समाचर्यमाणे एतस्मिन् द्विदिनात्मके सम्मेलने पर्यावरणविशेषज्ञाः, नीतिनिर्मातारः, कार्यकर्तारः च महत्वपूर्णेषु पर्यावरणीयप्रकरणेषु चर्चां समाचरन्ति। प्रधानमंत्री नरेंद्र मोदी नवदेहलीस्थं भारतमण्डपम् इत्यत्र TV9 नेटवर्क समिट इत्येतत् सम्मेलनं सम्बोधितवान्। अतः वैश्विकमञ्चे भारतस्य विवर्धमानं प्रभावं चर्चयन् भारतस्य आर्थिकविकासस्य भव्यगतिं प्रकाशितवान्। व्हाट इंडिया थिंक्स टुडे इत्येतस्मिन् विषये आयोजिते द्विदिवसीय कार्यक्रमे प्रधानमन्त्रिणा उक्तं यत् विदेशनीतौ भारतं प्रथमदेशः इत्येवं मन्त्रः सिद्धः। कार्यक्रमे राजनीति, खेल, चलच्चित्रोद्योग जगतः गणमान्याः प्रतिष्ठिताः अभवन्। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य अध्यक्षतायां समाचरिते केन्द्रीय परिषदः उपवेशने अनेके महत्वाधायि निर्णयाः गृहीतं गताः। केन्द्रीय परिषदः निर्णयान् सूचयन् केन्द्रीय मन्त्री अश्विनी वैष्णवः उक्तवान् यत् PLI वैद्युतापूर्ति श्रृङ्खला वैद्युत घटक विनिर्माण योजना केन्द्रीय प्रशासनिक कर्मचारिभ्यः सेवानिवृत्तिवेतनपराः योजनादयः प्रामुख्यं भजन्ते। संसदः अर्थसंकल्पना सत्रस्य द्वितीय चरणे अनेकानि महत्वपूर्णानि विधेयकानि अभ्युपगतानि। अनेकानि च अभ्युपगमनाय सूचीबद्धानि सन्ति। तावत् पत्तनपोत परिवहन जलमार्ग मन्त्रिणा सर्वानन्द सोनोवालेन प्रस्तुतं सामुद्रिक वस्तु वहन विधेयकं लोकसभया पारितम्। तत्रैव राज्यसभायाम् ऐषमः वायुयान वस्तुहित संरक्षण विधेयकं विचारार्थम् अभ्युपगमनार्थम् उपस्थापितम्। बिहार राज्ये ऐषमः आगामि विधानसभा निर्वाचनमालक्ष्य राजनीतिकदलानि सज्जतां समाचरन्ति। एतस्मिन् क्रमे भारतीय जनता पार्टीति दलस्य वरिष्ठः नेता केन्द्रीय गृहमन्त्री च अमित शाहः बिहार राज्यम् उपेत्य भाजपेति दलस्य नेतृभिः समम् आगामिनं निर्वाचनमुद्दिश्य रणनीतिविषये चर्चां कृतवान्। थाईलैंड म्यांमार इति देशद्वये अनेक भागेषु महता भूकंप प्रकोपेन महती जनधन हानिरभवत्। तावत् म्यांमार देशे 7.7 रिक्टर इति परिमितस्य तीव्र भूकंपनस्य पश्चात् अनेकेषु क्षेत्रेषु आपातकालस्थितिः घोषिता। भारतेन तावत् म्यांमार देशस्य सहायतायै हिंडन विमानपत्तन स्थलतः प्रायः 15 टनमिता सहायता सामग्री म्यांमार देशं प्रति प्रेषिता।
संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः उक्तवान् यत् भारत संयुक्तराज्य अमेरिका मध्ये वाणिज्यिककरविषये चर्चा जायमाना अस्ति। एतस्याः चर्चायाः सुष्ठु परिणामाः समागमिष्यन्ति। अत्रान्तरे संयुक्तराज्य अमेरिकीयः राष्ट्रपतिः प्रधानमन्त्रिणं नरेन्द्र मोदिनं सन्मित्रत्वेन अपि प्रतिपादितवान्। श्रीलंका देशस्य कोलंबो नगरे स्वामी विवेकानंद सांस्कृतिक केन्द्रे समायोजितं रामायण सम्मेलनं बीकानेर गुजरात विश्वविद्यालय कुलपतिभ्यां रामायण विशेषज्ञैश्च दृश्यश्रव्यतन्त्र माध्यमेन सम्बोधितं। तत्र सीता एलिया मनावरी मंदिर मुन्नेश्वर मंदिर इत्यादीनां प्रमुखस्थलानां प्रतिपादनं जातं यत्र भगवता रामेण शिवलिङ्गस्य स्थापना विहिता आसीत्। भारतीय ज्ञान परंपरा विकासेन सह संस्कृत पुस्तकालयानां संवर्धनार्थं त्रिदिवसीयः गोष्ठी विशेषः केन्द्रीय संस्कृत विश्वविद्यालयस्य इंदिरा गांधी राष्ट्रिय कला केन्द्रस्य च संयुक्त तत्त्वावधाने नवदिल्ल्यां समाचरितः। अत्र इंदिरा गांधी राष्ट्रिय कला केन्द्रस्य सदस्य सचिवः डॉक्टर सच्चिदानंद जोशी इत्यसौ पाण्डुलिपीनां वैभवं भारत प्रशासनस्य सम्बद्धं प्रयासविषयं च संसूचितवान्। गुरुग्राम स्थिते विश्व शांति केन्द्रे अहिंसा विश्व भारती संस्थानेन आध्यात्मिक व्याख्यानं मधुमेह रोगं चावलम्ब्य कार्यशाला समायोजिता। कार्यक्रमे मुख्य वक्ता पद्मश्री सम्मानितः डॉक्टर HR नागेन्द्रः योगस्य विभिन्न आयामानां विस्तृत सूचनां प्रकाशितवान्। तावत् संस्थानस्य संस्थापकः आचार्य लोकेशः उक्तवान् यत् योग ध्यानादिभिर् मानसिकी वैश्विकी च शान्तिः सर्वतः सम्भवा। दर्शकाः, प्रवाहि वार्तानां प्रस्तुतेः परम् अधुना अस्ति समयः वृत्तप्रस्तुतेः। किञ्च स्यादद्य विशिष्टं संस्कृतं वृत्तम्। योगेन सर्वं जगत् गतशताब्दीतः यया संस्थया सम्प्रकाशितं तस्याः एव संस्थायाः योगविद्या सम्प्रसारकं विशेषवृत्तं ससंस्कृतं पश्यन्तु भवन्तः। योग परंपरायाः संरक्षण संवर्धन क्रमे मठ मंदिराणाम् अध्यात्म केंद्रित संस्थानानां भवति महत्वपूर्णं योगदानम्। सनातन परंपरा संबद्धाः एताः संस्थाः प्राचीन रिक्थं सन्ततम् अग्रे सारयन्ति। रिक्थ संरक्षण क्रमे एतादृशी एव अद्वितीया संस्था अस्ति या हि शताधिकेभ्यः वर्षेभ्यः न केवलं भारते अपितु विदेशेषु अपि क्रियायोग माध्यमेन आध्यात्मिक चेतनां जागरयति। एषा संस्था अस्ति योगदा सत्संग सोसाइटी ऑफ इंडिया इत्याख्या, यस्याः स्थापनां परमहंस योगानन्दवर्यः 1790 ख्रीस्तीये वर्षे अकरोत्। क्रियायोगः एतस्याः संस्थायाः प्राणभूतः एतादृशः वैज्ञानिक प्रविधिः अस्ति यस्य नियताभ्यासेन मनुष्यः स्वचेतनायाः विस्तारं कर्तुं शक्नोति। योगदा सत्संग सोसाइटी इत्येतस्याः अथ तत्सम्बद्धानां संस्थानां विश्वस्मिन् 7 शताधिकानि केन्द्राणि सन्ति, यानि क्रियायोग परम्परायाः प्रवाहम् अग्रे सारयन्ति। संस्थायाम् एतस्यां प्रायः विशेष सत्संग कार्यक्रमाणाम् आयोजनं भवति एव। एतस्मिन्नेव क्रमे नोएडा स्थितः आश्रमः अग्रतां भजते। अनतिचिरमेव तत्र सत्संग विशेषः समायोजितं गतः, यत्र मुख्यातिथिरूपेण संस्थाध्यक्षः स्वामी चिदानन्दगिरिवर्यः क्रियायोगस्य माहात्म्यं प्रकाशितवान्। Really, this is the great need of our time. The great need of our time, and it's the great responsibility, I would say, of every sincere follower of Paramahansa Yoganandaji, everyone who follows his Kriya Yoga sadhana, to make themselves that living link between our present troubled and awakening world, let's say, still a long ways to go, but awakening world, and that vision of harmony, peace, abundance, and spirituality that is India's true legacy to the world. सत्संग कार्यक्रमे विदेश विदेशेभ्यः साधकानां सहभागिता एतस्याः संस्थायाः अथ च क्रियायोगस्य प्रमुखतां प्रमाणयति। श्री श्री परमहंस योगानंद जी, जिन्होंने जो सुविख्यात क्लासिक है, वर्ल्ड क्लासिक ऑटोबायोग्राफी ऑफ योगी, उसके लेखक हैं, और उनके द्वारा प्रतिपादित मार्ग है क्रिया योग मार्ग। ये जो क्रिया योग मार्ग है, ये
पतंजलि महर्षि के अष्टांग योग पर आधारित है, जिसमें ध्यान विशेष रूप से क्रिया योग पर आधारित ध्यान जो है इसकी नींव है, इसका आधार है। एषा तादृशी वैज्ञानिक ध्यान पद्धतिः अस्ति यस्याः प्रसारं स्वयं परमहंस योगानन्दवर्यः तत्पश्चात् दशनामी सम्प्रदायान्तर्गतं तदीया शिष्य परम्परा विश्वस्मिन् अकरोत्। एषः क्रियायोगः न केवलं मानसिकीं शान्तिं प्रददाति अपितु जीवनस्य प्रत्येकस्मिन् चरणे संतुलनस्य चेतनायाः च विस्तारं करोति। बदलाव तो बहुत ही ज़्यादा आपके अंदर आते हैं। आप रेस्टलेसनेस से काम शांत हो जाते हो। जब आप काम होते हो, आपका दिमाग शांत होता है, फिर आप वो चीज़ें ले पाते हो। और मैं तो यही कहूँगी कि हमें लगता है कि ये सब चीज़ें हमें नहीं करनी चाहिए, अभी तो टाइम पार्टी का है या ऐसा है, बट आई थिंक कि ये साइंटिफिक टेक्निक्स हैं। जब हम ये सब चीज़ें करते हैं, ये कुछ भी ऐसा डॉगमेटिक नहीं होता। हर एक चीज़ें साइंस के साथ बताई जाती हैं कि आपको कैसे करना है, क्या करना है। योगदात् सत्संग सोसाइटी ऑफ इंडिया विगतेभ्यः अनेकेभ्यः दशकेभ्यः भारतीयाम् अध्यात्म परम्परां वैज्ञानिकदृशा जनमनांसि यावत् प्रापयति। वस्तुतः स्वामी परमहंस योगानन्दवर्येण स्थापितं भारतीय ज्ञान परम्परायाः अद्वितीयं केन्द्रम् एतत् अद्यापि लक्षशः जनानां जीवन परिवर्तनस्य स्रोतोरूपं सत् योग परम्परां चिरस्थायिनीं करोति इति विशेषः। गवीश द्विवेदी विहितं वार्तावलीवृत्तं डीडी न्यूज़। वृत्तप्रस्तुतेः पश्चात् संवाद विशेषस्य प्रस्तुतेः समयः आगतः अधुना। भारतीय नववर्षारम्भः जायमानः साम्प्रतं नववर्ष समारम्भः तु तदा एव शोभते यदा प्रकृतिः अपि मानवचित्तम् उल्लासयति। चित्तगतेन उल्लासेन सह तथ्यानां कुशलप्रतिपादनरीत्या तावत् अद्य अस्माकं संवादातिथिः डॉक्टर मधुसूदन मिश्रः मन्ये सर्वान् भारतीय संस्कृतिप्रियान् तोषयेत्। भारतीय नववर्षारम्भः जायमानः अस्ति एव। तर्हि अद्य एतस्मिन् विषये एव प्रसिद्धः ज्योतिर्विद् डॉक्टर मधुसूदन मिश्रः एतस्मिन् विषये विज्ञापयेत् यत् किमस्ति स्वारस्यं भारतीय नववर्षारम्भस्य। वस्तुतः वर्षस्य तु सम्बन्धः मानवव्यवहारेण वर्तते। इदानीं भारतीयकालमानस्य या परम्परा, तस्यां परम्परायां मुख्यतया ये राजानः आसन् तैः स्वीये स्वीये समये काचन परम्परा प्रारब्धा। ताश्च परम्पराः वर्षरूपेण आरब्धा। तत्रापि एकः नियमः, यस्तावत् राजा स्वीये समये सम्पूर्णां प्रजां ऋणमोचनं कृतवान् सैव राजा शकस्य प्रारम्भाय अनुमतः वर्तते। तादृशस्तु एकः युधिष्ठिरः, शालिवाहनः, विक्रमादित्यः इत्येते तावत् आसन्। तत्र तेषु एकः यः क्रमः वर्तते वर्षस्य, स तु बहु प्रसिद्धः वैक्रमाब्दः अस्ति। तस्य वस्तुतः सञ्चालकः अथवा प्रवर्तकः वयं ब्रूमः विक्रमादित्यसमये उज्जयिनीनगरतः तस्य कालः आसीत्, समयस्यैव। परन्तु कालान्तरे वयं पश्यामः सौरगणनापेक्षया तस्य व्यवहारः मानवजीवने अत्यन्तं गरीयः आसीत्। सूर्यगत्या सञ्चालितस्य कालमानस्य श्रेष्ठत्वम् अस्माभिः उच्यते। तदरीत्या वैक्रमाब्दः प्रसिद्धः। ईसातः 50 वर्ष प्रागेव इति अस्माकं वैक्रमाब्दस्य प्रारब्धः। तदनन्तरं कालान्तरे तस्य गतिः आरब्धा। अतः पुनः शालिवाहनकाले शालिवाहनशकोपि वैक्रमाब्दानन्तरं 35 वर्षानन्तरम् अर्थात् ईस्वीयवर्षस्य 8 वर्षानन्तरं तस्य प्रवृत्तिः जाता। इत्थं व्यवहारे अस्माकं तु त्रयाणां प्रयोगः वैक्रमाब्दः, शकाब्दः, आधुनिकख्रीष्टाब्दः इत्येते त्रयः पक्षाः प्राप्यन्ते। परन्तु भारतीय या परम्परा वर्तते, भारतीयायां परम्परायां मुख्यतया सौरपक्षस्य या गणना सा तु वैक्रमाब्देन, चान्द्रपक्षस्य या गणना
सा तु शकाब्देन ईस्वीय व्यवस्थया या गणना सा जनवरी मासेन भवति। वैज्ञानिकता का अस्ति सूर्यस्य मेषराशौ संक्रमणकाले अयं वर्षारम्भः। चैत्रस्य प्रथमे एव दिवसे लङ्कानगर्याम् उदयाच्च भानोः तस्यैव वारे प्रथमं बभूव मधोः सितादेः दिनमासवर्ष युगादिकानां युगपत् प्रवृत्तिः इति आचार्य भास्करस्य वचनं शिरोमणौ प्राप्यते। अतः सृष्टेः अयं प्रथमदिवसः विद्यते इति धिया अयमेव वर्षारम्भकालः इति शास्त्रे निर्णीतः। अतः इयं तु अत्यन्तं वैज्ञानिकरीतिः अस्माकं कालगणनायाः वर्तते इत्येव निवेदयामि। अस्तु, वस्तुतः वैक्रमाब्दः अथवा शकाब्दः इति तत्र प्रसिद्धतमौ तत्र एवं वर्षमानौ इति अहं ज्ञातुकामः। वस्तुतः नाम नववर्षारम्भः यः साम्प्रतं जायमानः तस्य नाम विक्रमाब्देन सह सम्बन्धविशेषः। तर्हि परन्तु शकाब्दस्य अपि तथैव नाम वैशिष्ट्यम् उच्यमानं भवति सर्वत्र। तर्हि द्वयोः मध्ये यदि तत्र वैज्ञानिकता अधिका नाम कस्य, तर्हि भवतः किम् तत्र अभिमतं? वस्तुतः कालगणनाक्रमे उभौ पक्षौ समानौ एव, परन्तु वैक्रमाब्दे तु मुख्यतया सूर्यस्य मेषसंक्रमणं मुख्यमस्ति। सूर्यः यस्मिन् दिने मेषराशौ संक्रमति तत्तु सौरमानापेक्षया तस्य प्रारब्धं भवति वैक्रमाब्दस्य। परन्तु चैत्रशुक्लप्रतिपदि सृष्टिप्रारम्भदिवसे अस्माभिः शकारम्भः क्रियते। वैज्ञानिकतायाः यदि प्रश्नः भवति चेत् तत्क्रमे व्यावहारिकदृष्ट्या अस्माभिः शकाब्दः गृह्यते। तत्तु प्रायशः जनानां तिथीनां गणनाप्रसङ्गे सौकर्यम् आयाति इति कृत्वा तिथीनां गणना अङ्गुलिमाध्यमेन भवति। सौरमाध्यमेन आंशिकगणनाक्रमे प्रायशः सौकर्यं न भवति। सूर्येण कियन्मितेन कालेन एकः अंशः पूरितः इति गणनासौकर्यं नास्ति इति व्यवहारे किञ्चित् काठिन्यं भजते। अत एव वैक्रमाब्दस्य वैज्ञानिकता अत्यन्तं प्रासङ्गिकी, परन्तु व्यावहारिकगणनया तिथीनां गणनया च शकाब्दः इदानीं सर्वकारैः अङ्गीक्रियते। अतः चान्द्रसौर्योः समन्वयं विधाय वैक्रमाब्दशकाब्दयोः समन्वयं विधाय अस्माभिः अयं व्यवहारः प्रचाल्यते। परन्तु यदि भारतीयखगोलशास्त्रदृष्ट्या ब्रूमः तर्हि वैक्रमाब्दस्य काचित् विशिष्टा परम्परा। यतोहि सिद्धान्तेषु गुरोः संक्रमणवशात् बृहस्पतेर्मध्यमराशिभोगात् संवत्सरं सांहितिकाः वदन्ति अयं नियमः अस्ति। स च बृहस्पतिः यस्मिन् वैक्रमाब्दे अर्थात् सूर्यस्य मेषराशितः मीनराशिपर्यन्तं संक्रमिते यावन्मिते काले बृहस्पतिः राशिसञ्चरणं करोति सैव संवत्सरः। स च अयं संवत्शब्दः संवत्सरशब्दस्य मूलविशेषः। यथा अस्माकं शास्त्रेषु अस्ति रहस्यमेतद् देवानां न देयं यस्य कस्यचित् सुपरीक्षितशिष्याय देयं वत्सरवासिने। प्रायशः रहस्यविद्यानां ज्ञानं वत्सराय दीयते स्म, वत्सराय शिष्याय दीयते स्म। आशयः कः? यं शिष्यम् एकवर्षपर्यन्तं भवद्भिः दृष्टं वर्तते, यः शिष्यः दृष्टः वर्तते तस्मै एव शिष्याय ज्ञानं देयं। तदर्थं वत्सरशब्दः संवत्सरशब्दस्य अन्तर्निहितभूतः। अत एव गुरुशब्दस्य गुरुगत्या सूर्यगत्या चन्द्रगत्या च यावत्पर्यन्तं वैक्रमाब्दस्य पूर्तिः भवति तावत्पर्यन्तं स शिष्यः अनुपालनीयः, तदनन्तरं रहस्यविद्याः प्रदेयाः। अतः वैज्ञानिकतापि अस्ति, धार्मिकी भावनापि अस्ति, तयोः समन्वयोपि अस्ति इति प्रायशः त्रयाणां पक्षानां समन्वयः भारतीयकालगणनायां दृश्यते। एवं तर्हि विक्रमाब्दस्य नाम एषा आसीत् विशेषता। भारतीयं तत्र नववर्षम् अत्र भवद्भ्यः सर्वेभ्यः मङ्गलं तत्र आविष्कुर्यात्, माङ्गल्यम् इतोपि अधिकम् आविष्कुर्यात्। अतीव ज्ञानवर्धकः आसीत् संवादः एषः। नूनमेव वस्तुतः वार्तावल्यां सर्वदा संवादवैविध्यमेव प्रस्तोतुं प्रयत्यते अस्माभिः। सत्यं, नूतनप्रस्तुतिक्रमे मनोरञ्जनाय अधुना प्रस्तुमः तावत् सुमधुरस्वरवाद्यादिसंयुतं सङ्गीतनिर्झरीक्रमम्।
विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे प्रमथिनी सुगीता हि संगीतक्रमः एषः। दर्शकाः कथमस्ति अनुभवः, के च सन्ति परामर्शाः, कः च अस्ति प्रतिस्पन्दः इत्येतत् सर्वम् अवश्यं प्रदर्श्यमानेषु संकेतस्थलेषु प्रेषयन्तु। अधुना समयानुगुणं हि एतं प्रस्तुतिक्रमम् उपसंहर्तुं क्रमः अस्ति आगतः। अतः सम्प्रति विना विलम्बम् अनुज्ञापनीयाः भवद्भिः वयं वार्तावलीयाः अभिनवाङ्कसज्जतायै गन्तुम् आगन्तुं च आगामिनि एव सप्ताहे। तावत् शिवोस्तु शिवङ्करः शुभङ्करश्च अहरः। मेरी पसंद, मेरी पसंद, मेरी पसंद,
मेरी पसंद। हमारी पसंद। हम सबकी पसंद। मजबूत देश का मजबूत सरिया हो गया स्टील।